सहासीत सद्भिः कुर्वीत संगतिं सद्भिर्विवादं मैत्रीं च नासद्भिः किंचिदाचरेत्। हृदि सौजन्य धारकेभ्यः स्वीय संगत्या अस्माकं मानोन्नति वर्धकेभ्यः प्रियदर्शकेभ्यः प्रज्ञा अहं सविनयं नमो वचांसि समर्पयामि। संस्कृत सेवायां पदे पदे सुहृदः इव अस्मद् उत्साह विवर्धकाः प्रियाः प्रेक्षकाः प्रज्ञाकामः अहं सुनीलः जोशी नमो वाचा करोमि अभिनन्दनानां शतं शतं सर्वेभ्यः। सुनील, वार्तावली प्रेक्षक समीक्षक सदृशानां सतामेव संगतिः निश्चप्रचमिः अस्मान् संस्कृत संस्कृति माध्यमेन सत्पथे कर्मपथे च प्रेरयति अतितराम्। हे सुसंगते प्रज्ञे समीचीनम् आह भवति यथा पुष्पाश्रयात् शंभुशिरोधिरूढ़ा पिपीलिका चुंबती चंद्रबिंबं तथा एव कर्मपथ निरतानां सतां हि संगः सकलं प्रसूते। अतः प्रिय दर्शकाः, एतादृशानां जितेन्द्रियाणां कर्मपथारूढानां निष्काम कर्म विषये वर्णयति अद्यतनं हृद्यं सुभाषितम् इत्थम्। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। जो योग से संयुक्त है, जिसका हृदय संशुद्ध है, जिसने स्वयं को जीत लिया है, जो जितेंद्रिय है और जिसकी आत्मा सभी प्राणियों की ही आत्मा है, ऐसा कर्मयोगी कर्म करता हुआ भी उनसे अलिप्त रहता है। The karma yogis who are of purified intellect and who control the mind and senses see the soul of all souls in every living being. Though performing all kinds of actions, they are never entangled. सुभाषितम् एतत् सम्यक् संदिशति। प्रज्ञे अहं विभावयामि यत् यः अद्वैत भाव भरितः जितात्मा खलु सः एव एतस्मिन् लोके आत्मानं सम्यक् प्रबन्धयितुं सक्षमः। सुनील, किन्तु एषः लोकः तु संयतः असंयतः च इति द्विधात्मकः न वा? सत्यं दर्शन शास्त्र रुचिमते प्रज्ञे द्वैतात्मकं जगत् एतत् प्रवाहि वार्ता माध्यमेन अति सुस्पष्टं ज्ञायते। अतः दर्शक सहितं जागतिकाः घटनाः दृष्टिपथं करोतु इति। प्रधानमंत्री नरेंद्र मोदी उत्तर प्रदेशस्य जलौन जनपदस्य कथेरी ग्रामे बुन्देलखण्ड एक्सप्रेसवे इत्येतस्य शुभारम्भं कृतवान्। 50,000-1414 कोटि रूप्यकान्विता प्रायः 300 लम्बिता एषा एक्सप्रेसवे परा परियोजना बुन्देलखण्ड क्षेत्रे औद्योगिक विकासं सबलयिष्यति, स्थानीय युवजनान् लाभेन संयोजयिष्यति। प्रधानमंत्री नरेंद्र मोदी झारखण्डस्थे वैद्यनाथ ज्योतिर्लिंग मंदिरे सश्रद्धं सविधानं च पूजार्चनादिकं सम्पादितवान्। तेन राष्ट्रोन्नयनार्थं भगवतः शिवस्य विशेषाराधना कृता। इतः प्राक् प्रायः 16,000 कोटितः अपि अधिक राशि समन्वितानाम् अनेकासां परियोजनानां युगपदेव शुभारम्भः शिलान्यासः अपि प्रधानमन्त्रिणा कृतः। प्रधानमंत्री नरेंद्र मोदी नव संसद भवन छद्यां राष्ट्रप्रतीक चिह्नस्य अशोकस्तम्भस्य अनावरणं कृतवान्। अत्रत्यः कांस्य निर्मितः अशोकस्तम्भः 9,500 किलोग्राम भारयुतः 6.5 सम्मितोच्चः च परिकीर्त्यते। अत्र अवसरे प्रधानमन्त्रिणा सम्बद्धे निर्माणकार्ये संलग्नैः श्रमिकैः सह संवादः अपि साधितः। गुजरात, महाराष्ट्र, मध्य प्रदेश, तेलंगाना राज्यानि समेत्य अनेक राज्येषु अधिकवृष्टिवशात् जलविप्लवाच्च साधारणं जनजीवनं दुष्प्रभावितम्। गुजरातस्य नवसारी वलसाड क्षेत्रतः बृहत् संख्यायां जनाः ससुरक्षं प्रापिताः। जलप्लववृष्टित्रस्तान् जनान् यावत् दैनन्दिन सौविध्य प्रापणार्थम् अनेकत्र राष्ट्रियापत् प्रतिकारबलं समेत्य साहाय्य प्रापकाभिकरणानि संलग्नानि सन्ति। मे मासे देशस्य औद्योगिकोत्पादने प्रतिशतं 9 सम्मितं वर्धनमस्ति अंकितम्।
विनिर्माणक्षेत्रीयम् उत्पादनं तावत् प्रतिशतं 20% अपि अधिकं वर्धनं साक्षात् कृतवत्। महार्गतायाः प्रातिशत्यमपि जूनमासे 7% किञ्चिदधिकमेव अंकितम् अभवत्। शिवमन्दिरेषु मन्त्रोच्चारैः सह श्रावणमासिकः आरम्भः दिव्यतां प्राप्नोति। देशस्य प्रसिद्धतीर्थस्थलेभ्यः शिवभक्तिपरा यात्रा समारब्धा अस्ति। शिवभक्ताः गङ्गाजलाभिषेकपूर्वकं भगवन्तं शिवं सश्रद्धम् आराधयन्तः दरीदृश्यन्ते। प्रसिद्धया टाइम इत्याख्यया पत्रिकया जगतः 50 महनीयस्थानानाम् एषः सूची ख्यापिता अस्ति, यत्र भारतस्य अहमदाबादनगरम् अपि योजितम्। टाइम इत्येतया पत्रिकया साबरमती नद्याः तटे स्थितस्य गान्ध्याश्रमस्य अथ नवरात्रोत्सवस्य च उल्लेखपूर्वकम् अहमदाबादनगरम् अत्र योजितम्। तावत् अहमदाबादमतिरिच्य एतस्यां सूच्यां केरलराज्याय अपि स्थानं दत्तमस्ति। सुनील, द्वैतात्मिकाः राष्ट्रियाः अन्ताराष्ट्रियवार्ताः तु संवीक्षिताः अस्माभिः। अतः चिन्तयामि यत् कस्मिंश्चिदपि राष्ट्रे आन्तरिकं बाह्यं वा सङ्कटं भवतु, तत् समये प्रबल नेतृत्वशक्तिः आवश्यकी। निश्चयेन प्रज्ञे। अस्माकं सुरम्यं राष्ट्रम् अपि काले काले सङ्कटापन्नं जातम्, वैदेशिकैः आक्रान्तिभिः। परं राष्ट्रवीराः अस्माकीनाः हुतात्मयज्ञे अहर्निशं जुह्वति आत्मानं निष्कामभावपूर्वकम्। सत्यमुदीरितं भवता। अन्यतमेषु एतादृशः राष्ट्रनायकः आसीत् आन्ध्रकेसरी स्वातन्त्र्ययोद्धा अल्लूरी सीताराम राजुः। सत्यं प्रख्यापयति प्रज्ञे। स्वकीये 18 एव वर्षे सन्न्यस्तः एषः महान् प्रकृतिप्रेमी राष्ट्रप्रेमी च आङ्ग्लशासकानाम् अन्यायव्यवहारविरुद्धं कृतवान् प्रबलं प्रतिरोधम्। सुनील, अपि भवान् जानाति सद्यः एव एतस्य निष्काम राष्ट्रभक्तस्य अवदानं स्मरद्भिः देशवासिभिः तस्य 25-उत्तरैकशततमी जयन्ती आचरिता इति। आम् प्रियवादिनी प्रज्ञे, मन्ये अस्मत्प्रियदर्शकाः अपि समुत्सुकाः स्युः तद् विषये अधिकं ज्ञातुम्। अतः प्रेक्षकाः पश्यन्तु वृत्तम् अल्लूरी सीताराम राजवर्यम् अधिकृत्य इत्थम्। भारतभूम्यै अत्रत्य सन्ततिभ्यश्च सर्वस्व समर्पणशीलानां महानायकानां सुदीर्घा अस्ति परम्परा। अथ परम्परायाः एतस्याः शृङ्खलायाम् अग्रगण्यत्वं भजते आन्ध्रप्रदेशस्य अल्लूरी सीताराम राजुवर्यः। प्रधानमन्त्री नरेन्द्र मोदी नातिचिरमेव आन्ध्रप्रदेशयात्राक्रमे तदीयां 25-अधिकैकशततमीं जन्मजयन्तीम् उपलक्ष्य विशालप्रतिमाम् अनावृतवान्। तं महनीयं क्रान्तिकारिजनं तद्योगदानं च संस्मृतवान्। आजादी का संग्राम केवल कुछ वर्षों का, कुछ इलाकों का या कुछ लोगों का इतिहास सिर्फ नहीं है। ये इतिहास भारत के कोने कोने और कण कण के त्याग, तप और बलिदानों का इतिहास है। अध्ययन काल एव तेन स्थानीय समस्याः, वैदेशिकानाम् अन्यायपूर्ण विधिव्यवस्थाः च बहु विचारिताः। 18 वर्ष वयसि गृहत्यागानन्तरं तपस्याम् आचरितुं सः वनं प्रातिष्ठत। कथ्यते यत् तेन अस्मिन् अवधौ एव संस्कृतशास्त्राणां गहनम् अध्ययनं कृतम्। ज्योतिषशास्त्रे च सविशेषं कौशलम् अर्जितम्। सीताराम राजू इत्यनेन अन्य मम्मी की छुटकी, डैडी की गुड़िया, पल में जो भर दे खुशियों से दुनिया। खट्टी मीठी बातें, मस्ती मुलाकातें, दिल में बसी सबके इस घर की बेटियां।
हर घर के हर दिल में बसा अमूल ताजा, हमेशा फ्रेश। इस घर की बेटियां। न्याय विरोधे वनवासी जनाः संघटिताः। अथ 22-उत्तरैकोनविंशतिशततमे वर्षे सशस्त्र विद्रोहः प्रारब्धः। विद्रोहः एषः रम्पा विद्रोहः इति आख्यायते। आङ्ग्लेयाः तस्मात् अत्यन्तं भीताः भवन्ति स्म। आङ्ग्लेयैः तु सकले अपि क्षेत्रे सुरक्षा व्यवस्था इतोपि दृढीकृता, परं सः सीताराम राजुः तेषाम् अधीने न आयातः। अन्ततः 24-उत्तरैकोनविंशतिशततमस्य वर्षस्य मे मासस्य 7 दिनाङ्के महान् स्वातन्त्र्यनायकः ब्रिटिश शासनेन निगृहीतः। तेन सशौर्यं सर्वं साक्षात्कृतं, परम् अन्ते आरक्षिदलस्य गोलिकाभिः सह प्रहृतः एव। परन्तु गोदावरी नद्याः काननैः यः स्वातन्त्र्यदीपः अल्लूरी सीताराम राजू इत्यनेन प्रज्वालितः, सः दीपः पूर्णप्रकाशेन सह अद्य अपि सुदीप्यते। एतस्य महतः सेनानायकस्य च गाथामपि स्मारयति इति। गोदावरी क्षेत्रस्य वनवासिषु तस्य बहु प्रभावः आसीत्। तेषां कृते स नायकः आसीत्, अत एव वनवासिभिः प्रेम्णा सः वननायकः इत्यपि आख्यातः। वार्तावली वृत्तं डीडी न्यूज़। अहो धन्या भारत भूमिः एषा, यत्र तेजसा पवित्रिताः अध्यात्मनिरताः राष्ट्रसेवकाः च अल्लूरी सीताराम राजू सदृशाः भवन्ति स्वातन्त्र्यवीराः। सत्यं प्रज्ञे, एतस्मात् एव कारणात् भारत भारती प्रीतियुताः हि मानसाः समये समये भारतं समागत्य आत्मानं धन्यं मन्वते। सुष्ठु वदति भवान्। क्षेम विधायिनीं भारत भारतीं हि निध्याय फ्रांस देशीयः एकः सुख्यातः सुजनः अस्माकं त्रिज्या प्रभागीयः अतिथिः साम्प्रतम्। प्रिय प्रेक्षकाः, सत्यं ब्रवीति एषा सुमधुर हासिनी। फ्रांस देशीयः भारत प्रेमी एषः कोम कार्पेंटियर नामधेयः स्वीयानुसन्धान यात्रादिकं प्रस्तौति एतस्मिन् विशेष संवादे। पश्यन्तु तावत्। From India to Infinity अथा इंद्रप्रस्था रिविजिटेड इत्येतादृशानां पुस्तकानां लेखकः पाश्चात्य विशारदः अथ भारतविद् अपि कोम कार्पेंटियर डे गॉर्डन महोदय। कोम कार्पेंटियर वर्य भवतां वार्तावल्यां स्वागतमस्ति। देवाः, असुराः, यक्षाः, राक्षसाः, गन्धर्वाः एवं विधाः शब्दाः नाम भारतीय पुराणादिषु प्रसृताः सन्ति। तर्हि नाम अत्र सर्वं सत्यं नास्ति, सर्वं सत्यमस्ति इत्यत्र एव विवदमानाः भवन्ति सर्वे, नाम पाश्चात्याः वा भवेयुः, भारतीयाः वा भवेयुः। परन्तु वस्तुतः ईदृशाः शब्दाः साङ्केतिकाः, सिम्बालिक् इति यत् वदामः आङ्ग्लभाषायां। तर्हि एतस्मिन् विषये भवतां किम् अभिमतं, यत् एतस्य कः अर्थः भवितुं शक्नोति, आधुनिके यदि परिदृश्ये व्याख्या भवितुं शक्यते यदि तर्हि? Western civilization in the last 300-400 years is probably the only one which has increasingly denied or ignored the existence of all these superior beings, trying to make man the supreme intelligent being in the universe and denying that there was any other creature above him, whether people were religious and believed that there is only one God, and beneath God there is only man, and then all the other creation which is below or beneath man, or whether they are atheistic and believe that there is nothing above man, and that man is the supreme creation of life. Now, this is found to be increasingly untenable, because all the observations that have been accumulating, especially in the last 100 years, and more so today,
show that there are far higher creatures who in some way descend around us and sometimes into us. And this is one of the explanations for the concept of avatar, because we realize that biological life is a manifestation or an expression of a higher life. In other words, the life in the physical body, Annamaya Kosha, is derived from the higher koshas. And therefore, this is becoming a scientifically recognized fact. And I could quote, I could mention many scientific references to that effect, but of course, I will not have time to do so in this brief interview. Okay. विमानशास्त्राणां तत्र बहु प्रसिद्धिः अस्ति विमानानां भारतीयसंस्कृत्यां नाम पुरातनकालतः एवं बहूनि उल्लेखादीनि प्राप्यन्ते रामायणादिषु पुराणादिषु परन्तु आधुनिके वैज्ञानिके युगे तेषां किम् औचित्यं तद्द्वारा किम् अत्र निष्कासयितुं शक्यते इति भवादृशः कश्चन पाश्चात्यः एव वक्तुं विशेषतः अर्हः यत् एतस्य साम्प्रतं किम् औचित्यं किं नाम प्रासङ्गिकत्वं विमानदासना astine gevyani rupani, which means that even then, not so long ago, 3rd century BCE, they knew and they observed creatures coming down on Earth in their flying vehicles. And as you know, and as we should all know, in these days now, the US Congress and Senate together are holding again hearings of astronauts, pilots, and military officers with regard to their constant interaction with what they call extraterrestrial crafts. Now, these craft have many of the particularities of the capabilities that are enumerated in some of the scriptures, such as, for example, the Vayamanika Prakarana, but also there is a whole Tantra, there is the whole literature which is dedicated to the Vimanas, in the many forms of Vimanas, just like we have many forms of spacecraft that sometimes have several hundred meters in length. I'm talking about modern observations controlled by the Pentagon, by the military of the various countries in the world. And therefore we see that this is not just a legend, it is not just a story born of imagination, but it is the recognition of a very real aspect of life that we are becoming more and more aware of, and that will become again very active in our in the future of our civilization, just as it was in the time of the Vedas and the Itihasas and Kavyas, as we can read. शोभनम् तत्र मिथोस् अथवा नाम मिठास् अथवा मठास् इति अरबी भाषायां यथा भवति तर्हि इत्येतादृशानां शब्दानां सान्निध्यं यद् अस्ति वस्तुतः तद् एकं तथ्यं निरूपयति यत् समेषाम् एकत्वम् अस्ति इति भवान् तत्र संस्कृतविज्ञः तर्हि एतादृशान् शब्दान् कथमिव समीक्षते Mithya has become in Greek mythos, and in Greek mythos means a word or a saying or a story. So even Plato, who was, as almost you might say, a modernist thinker in his day, said that there is more truth in mythos, in myth, than there is in factual accounts of things. Why? Because the mythos, the mithya, refers to, of course, appearances, but it tells them in a way that hints at the deeper hidden reality behind them. So in a way, the mithya can lead us to the satyam, because through stories, through, again, kathas, through itihasas, it tells us the real essence of existence and of reality. And matal in Arabic, which originally means an image, like, it's a comparison. It is also a way of saying through something which is not what you want to know, I am showing you what you want to know. In a sense,
it means that you are using an image or an analogy to point to the truth. And since the truth is not really to be spoken about because it is. पापा यहाँ से अपना प्लॉट शुरू होता है। मैं आपको लेआउट दिखाता हूँ। ये आपका रूम और ये साथ में बैल्कनी और इस मिट्टी पे घर। पापा सब सोच बेटा, घर जिंदगी में एक ही बार बनता है, इतना भी नहीं सोचा तूने। भरोसा रखिए, घर मजबूत ही बनेगा। एक है जमीन मेरी, एक है मौका मेरा, इसमें सब लगाऊंगा, अपने इरादों से मजबूत एक घर बनाऊंगा। हाँ शुक्ला जी, भिजवाना सिर्फ अल्ट्राटेक ही। मान गया बेटा, पर अल्ट्राटेक ही क्यों? आप ही ने तो कहा था कि घर जिंदगी में सिर्फ एक ही बार बनता है। घर एक तो सीमेंट भी नंबर 1 ना पापा। घर एक, मौका एक, इसलिए सीमेंट भी देश का नंबर 1। अल्ट्राटेक, इंडियाज नंबर 1 सीमेंट। Indicible, it cannot be spoken. You have to use words which in a way are another kind of mithya. भवान् भारतविदपि भवदीयं पुस्तकम् एकमस्ति इन्द्रप्रस्थ रिविजिटेड्। तर्हि वयम् अत्र नवदिल्ल्यां स्मः। तर्हि दिल्ल्याः इतिहासविषये, वस्तुतः इन्द्रप्रस्थ इत्यस्य इतिहासविषये भवान् किमपि नवीनं तथ्यम् अत्र प्रकाशयितुं शक्नोति? Indraprastha in particular is essentially the land of Pandavas, and more particularly the land of Indra, and also of Arjuna, his son, because there were 4 other Prasthas. And Prastha is a name that you find in many languages all over the world. It is pratum in Latin, Latina Pasha, which also means the same thing. It means a land or a field which is under the control of the king. And we know that Indraprastha, in the times of Mahabharata, extended all the way from what is now Puranakila and south of Puranakila, all the way to the Nigambod Ghat on Yamuna. So it was a very large piece of land. It was the domain of Arjuna, and this has been its vocation since that time. So the very notion of Indraprastha as a sort of an archetype of the city, where we know that Maya, the architect, buried some very hallowed relics, in fact, taken from the Himalayas, from Mount Meru, and in particular, a Vajra made with the bones of Dadvich Rishi. So this is still buried under Delhi, and this is the key to the power that lies in Indraprastha. सम्यक्। महोदय, भवत् प्रतिपादितैः वचनैः नाम न केवलं भारतीयाः अपि तु पाश्चात्याः येऽपि सन्ति तेऽपि नाम प्रेरिताः भवेयुः भारतम् अधिकं ज्ञातुम्, अथ विशेषतः ईदृशी प्रवृत्तिः अपेक्षिता भवति यत् पाश्चात्याः अथवा भारतीयाः येऽपि सन्ति ते परस्परं सम्मिल्य विशेषतः शोधादिकं कुर्युः इति। भवतां वचनानि एव वस्तुतः प्रेरकाणि। नमो नमः। प्रणाम। सुनील हृदय विलासकः ज्ञानवर्धकः च संवादः श्रुतः अस्माभिः। साधु उक्तवती भवती। कोम कार्पेंटियर वर्य सदृशाः प्राच्य विद्यान् वीक्षकाः हि सुजनाः पाश्चात्य देशेषु भारतस्य सम्यक् चित्रम् उपस्थापयितुं समर्थशीलाः। अवश्यम्। प्राच्य सुसंस्कृति संधारकाः हि वस्तुतः आदर्शरूपाः। सुनील, न विस्मर यत् अधिगतानि दर्शकवृन्दद्वारा विलिखितानि प्रतिक्रिया स्वरूपाणि पत्राणि अपि अनेकानि अस्माभिः। अहो अस्माकं लघु लघु प्रयासार्थं सत्प्रेरणे समर्थने च वार्तावली वीक्षकाः सदा एव सिद्धाः पथ प्रदर्शन सहायकाः। सत्यम्। विगताङ्कान् संवीक्ष्य दर्शक प्रतिस्पन्दनानि तावत् प्रकाशनीयानि अस्माभिः। नमस्कारः। गत शनिवासरस्य वार्तावल्यां स्वामी श्री वासुदेवाचार्येण सह विशेष संवादः बहु उत्तमः आसीत्। तस्मात् कारणात् संस्कृतभाषायां साहित्यश्च मम ज्ञानम् अधिकम् अभवत्। सुभाषितं समीचीनं, गीतानुवादोऽपि सम्यक्। नमो नमः। सप्तवर्षपूर्त्यवसरे समस्तान् सदस्यान् मम कोटिशः शुभाशयाः।
अद्यतनस्य सप्तपदी नाम्ना विशेषः कार्यक्रमः अत्युन्नतं शिखरं पदे पदे उपसरितः दृष्ट्वा अतीव सन्तुष्टा जाता। सप्तगुणाभिः समाविष्टैः सुभाषितेन कार्यक्रमस्य आरम्भः शोभनीयः आसीत्। गुजरातस्य पावागढ प्रान्ते कलिकामन्दिरस्य दर्शनं ज्ञानं च शोभाम् अवर्धयत्। नवयुवकः उज्ज्वल राजपूतः सचित्रं नूतनाविष्कारं मे प्रोत्साहत्। संस्कृतस्य साहाय्येन तन्त्रज्ञानस्य आविष्कारे उज्ज्वलः नायकः भवेत् इति आशास्महे। पुणे स्थित श्री किशोरः शेवडेवर्यं बहवः शुभाशयाः। अग्रे अपि बहवः सप्तवर्षाणि पर्यन्तं वार्तावली गच्छेत् इति प्रार्थये। शोभनम्। सम्प्रति सत्प्रेरणे समर्थने च ये अस्मदीयाः लघु प्रयासाः तेषु अन्यतमा राजते गीतानुवाद स्पर्धा। आम्, अथ तस्याम् एव पाक्षिक्यां गीतानुवाद स्पर्धायां चितम् अस्ति गीतम् एतत् इति दर्शकाः स्मरेयुः एव। ठंडी हवा काल घटा आही गई झूम के, प्यार लिए डोले हंसी नाच दिया घूम के। ठंडी हवा काल घटा आही गई झूम के, प्यार लिए डोले हंसी नाच दिया घूम के। दर्शकाः यथाशीघ्रं दिनद्वयाभ्यन्तरं स्वकृतं गीतानुवादं प्रेषयन्तु भवन्तः। ततः अग्रिमे एव अंके गीतानुवाद प्रचालनं करिष्यते अस्माभिः। सम्प्रति तु वयम् अनुज्ञापनीयः एव प्रियदर्शकाः, यतः अस्मदर्थं निर्धारितः अर्धहोरावधिः समाप्तिं प्रति याति अधुना। परम् अग्रिमे अंके पुनरपि एतस्मिन्नेव समये संस्कृताङ्कम् अभिनवम् आदाय उपस्थिताः भविष्यामो वयम् इति सादरं विनिवेदयन्तः एतद् गीत प्रचालनपूर्वकम् अभिवादयामहे संगीत गीत प्रियान् सर्वान्। नमो नमः। ॐ नमः शिवाय। शिवाय शिवाय ॐ नमः शिवाय नमो नमः शिवाय, ओम नमो नमः शिवाय, ओम नमो नमः शिवाय, ओम नमो नमः शिवाय। महादेव शिव शंभो।